तर्हि एवं वर्णसमाम्नाय विषये अध्ययनं विहितम्। अधुना किमुक्तमस्ति? येषाम् अन्त्या इतः, येषां नाम चतुर्दशसूत्राणां यः अन्तिमः वर्णः अस्ति सः इत्संज्ञकः अस्ति। चतुर्दशसूत्राणां यः अन्तिमः वर्णः सः इत्संज्ञकः अस्ति। तर्हि प्रश्नः भवति, केन सूत्रेण इत्संज्ञा कृता? एतेषां चतुर्दशसूत्राणाम् अन्त्यवर्णस्य इत्संज्ञा केन सूत्रेण कृता इति प्रश्नः समुदेति। तर्हि अन्त्य हलाम् इत्संज्ञा विधायकं सूत्रमस्ति हलन्त्यम्। किं सूत्रमस्ति? हलन्त्यम् इति सूत्रमस्ति। हलन्त्यम् इति सूत्रमस्ति। यदि प्रश्नः भविष्यति न वा, अन्त्यः इतः अस्ति तर्हि केन सूत्रेण संज्ञा, तर्हि अयं प्रश्नः समुदेति। अतः इत्संज्ञा विधायकं सूत्रं लिखति हलन्त्यम्। हलन्त्यम् इत्यनेन सूत्रेण इत्संज्ञा विद्यते। अधुना अस्य सूत्रस्य कः अर्थः इति विचारः कर्तव्यः अस्ति। तर्हि येषाम् अन्त्या इतः इति उक्तमस्ति। अतः एतेषां चतुर्दशसूत्राणाम् अन्त्यवर्णः इत्संज्ञकः अस्ति। तस्य इत्संज्ञा केन सूत्रेण भवति इति प्रश्नः समुदेति। तदा उत्तरमस्ति हलन्त्यम् इति सूत्रेण भवति। अन्त्यवर्णानाम् इत्संज्ञा केन सूत्रेण भवति? हलन्त्यम् इति सूत्रेण भवति। कथं, कः अर्थः अस्य सूत्रस्य इति चिन्तनीयम् अस्ति। तर्हि यदा कस्यचित् सूत्रस्य अस्माभिः व्याख्यानं क्रियते, अर्थः कः इति यदा प्रतिपाद्यते, तदा आदौ पदच्छेदः कर्तव्यः। सूत्रे कति पदानि सन्ति इति आदौ चिन्तनीयम्। हलन्त्यम् इति सूत्रमस्ति। अस्मिन् सूत्रे द्वे पदे स्तः। एकं हल् इति पदमस्ति, द्वितीयम् अन्त्यम् इति पदमस्ति। हल् इदं प्रथमान्तं पदमस्ति। हल् इत्यत्र प्रथमा एकवचनमस्ति। तस्मात् हल् इति कीदृशं पदमस्ति? प्रथमान्तं पदमस्ति। अन्त्यम् इदमपि प्रथमान्तं पदमस्ति। नपुंसके यथा ज्ञानं ज्ञाने ज्ञानानि इति प्रयोगः भवति, तथैव अन्त्यम् अन्त्ये अन्त्यानि इति प्रयोगः भविष्यति। तस्मात् अन्त्यम् इदमपि प्रथमैकवचनान्तं पदमस्ति। हल इदमपि प्रथमैकवचनान्तं पदं भवति। हल पुनः अन्त्यम्। तदनन्तरं सूत्रे यानि पदानि सन्ति तैः पदैः सम्पूर्णः अर्थः भवति न वा? यदि तैः एव पदैः अर्थः भवति चेत् क्लेशः नास्ति, किन्तु सूत्रे यानि पदानि सन्ति तैः
अर्थः न सम्भवति तर्हि तस्मात् पूर्वं यानि सूत्राणि सन्ति तेभ्यः सूत्रेभ्यः इष्टं पदं तत्र अनुवर्तनीयम्। यथा कश्चित् वदति रामः ग्रामं, कः अर्थः? रामः इति उक्तं, ग्रामम् इति उक्तं, तर्हि सर्वत्रैव अस्ति। नाम व्यवहारे अपि वयं तथा प्रयोगं कुर्मः। सामान्येन सर्वदा क्रियते। जाओ, अब तुम अपने से समझ लेना है उसको। तुम जाओ नहीं बोलता, गच्छ, आगच्छ। ग्रीष्मकालः अस्ति, व्यजनं न चलति, व्यजनं तो चालय, स्वयमेव ऊहनीय। शैत्यं कश्चित् अनुभवति चेत् पुनः व्यजनं चलति चेत् व्यजनम्, अथवा पिधेहि, किं पिधेहि, तर्हि तेन चिन्तनीयमस्ति अधुना किं चलति, यस्य विधानं कर्तव्यमस्ति। सः पश्यति यत् व्यजनं प्रचलति, तस्मात् तत्पिधानविषये वदति। तस्मात् व्यजनं पिधेहि, व्यजनम् इति अर्थं सः स्वयमेव तत्र योजयति। अतः बहुधा व्यवहारे संपूर्णं वाक्यम् अस्माभिः नोच्यते। कदाचित् एकं पदम् उच्यते, कदाचित् पदद्वयम् उच्यते, पुनः सर्वासु भाषासु तथा व्यवहारः भवति। अतः योग्यस्य पदस्य अस्माभिः व्यवहारे योजनं क्रियते। सूत्रेषु अपि तथा अस्ति, किन्तु अत्र अस्माभिः स्वपक्षतः किमपि पदं योजयितुं न शक्यते। सूत्रेषु एव योग्यं पदं द्रष्टव्यं। तस्मात् सूत्रादेव योग्यपदस्य योजनं भिन्नसूत्रे कर्तव्यम्। रामः ग्रामम् इति कथनेन कश्चित् अर्थः नागच्छति। अतः गच्छति इति पदं यदा योज्यते तदा रामः ग्रामं गच्छति, इष्टार्थः आगच्छति। अतः हलन्त्यम् इत्यस्य अर्थः अस्ति अन्त्यं हल्। एतेन किम् अन्त्यं हल् किम्? सम्पूर्णार्थः न भवति। अतः एतस्मात् सूत्रात् पूर्वम् एकं सूत्रमस्ति उपदेशे जनुनासिक इत्। तस्मात् सूत्रात् इत् इति पदस्य अनुवृत्तिः क्रियते। कस्य अनुवृत्तिः क्रियते? इत्। पुनः स्यात् इति क्रियापदस्य प्रयोगः क्रियते। तेन वाक्यं भवति अन्त्यं हल् इत् स्यात्। अन्त्यं हल् इत् स्यात्। ठीक है। एकं वाक्यमस्ति रामः ऋच्छति। अस्य कः अर्थः? रामः, अत्र तु गम् धातुः नास्ति। कः अर्थः? क्या?
रामः सेधति इत्यस्य कः अर्थः? गमनार्थे अस्ति, तस्मात् रामः सेधति इत्यस्य अर्थः रामः गच्छति। ठीक है। रामः रिच्छति इत्यस्य कः अर्थः? रामः वद इत्यस्य कः अर्थः? अस्य वाक्यस्य अर्थः भवद्भिः कुतः वक्तुं न शक्यते? कारणं वदन्तु। असदु अस्ति। रामः गच्छति इत्यस्य अर्थः कथं वक्तुं शक्यते? रामः वदः, रामः न, रामः वदः इदं पूर्णं वाक्यमस्ति, शुद्धं च अस्ति। अधुना अर्थं वदन्तु। अशुद्धं नास्ति, पूर्णम् अस्ति इति मया प्रतिपादितम्। अधुना अर्थं वदन्तु। रामः रिच्छति इति पूर्णं वाक्यमस्ति, शुद्धं च अस्ति। अधुना अर्थं वदन्तु। कारणम् इदं नास्ति। कारणम् अस्ति, रिच्छति इत्यस्य कः अर्थः इति न ज्ञायते। रामः गच्छति, रामः इत्यस्यापि अर्थः ज्ञायते, गच्छति इत्यस्यापि अर्थः ज्ञायते। तस्मात् रामः गच्छति इति वाक्यस्य अर्थः वक्तुं शक्यते। रामः सेधति, अत्र रामः इत्यस्यापि अर्थः ज्ञायते, सेधति इत्यस्यापि अर्थः ज्ञायते। तस्मात् अर्थः वक्तुं शक्यते। रिच्छ धातु अपि गमनार्थे अस्ति। रिच्छति इत्यस्यापि गच्छति इत्यर्थः। तदा रामः पाचकः इत्यस्य कः अर्थः? रामः पाचकः, पाककर्ता रामः। वक्ता अस्मिन् एव अर्थे वदः इति प्रयोगः अस्ति। रामः वदः इत्यस्य अर्थः अस्ति रामः वक्ता। तस्मात् तर्हि अधुना कारणं किं वदन्तु, कुतः अर्थः नोक्तः? वदः इति पदस्य कः अर्थः इति ज्ञानं नैवासीत्। रिच्छति इति पदस्य कः अर्थः इति ज्ञानं नैवासीत्। तस्मात् वाक्यं यदस्ति तस्मिन् वाक्ये यानि पदानि सन्ति तेषाम् अर्थः ज्ञायते चेत् संपूर्ण वाक्यस्य अर्थः वक्तुं शक्यते। वाक्ये प्रयुक्तस्य यदि वाक्ये 10 पदानि सन्ति, 9 पदानाम् अर्थः ज्ञायते, एकस्य अर्थः न ज्ञायते चेत् संपूर्ण वाक्यस्य अर्थः न वक्तुं न शक्यते। तस्मात् वाक्यार्थ ज्ञानाय आदौ पदानां ज्ञानम् अपेक्षितं भवति। पदानाम् अर्थः ज्ञायते चेदेव वाक्यस्य अर्थः ज्ञातुं शक्यते। पदानाम् अर्थः न ज्ञायते चेत् वाक्यार्थस्य ज्ञानं न भवति। तस्मात् पदज्ञानं तदनन्तरं पदार्थज्ञानं। गच्छाम्यहम् इति उक्तम्। अभी गच्छाम्यहम् में पद क्या है? गच्छाम्य हम, ऐसा करेगा तो अर्थ पता चलेगा। तस्मात् गच्छामि इति एकं पदम् अस्ति, अहम् इति एकं पदम् अस्ति, पुनः अहम् इति प्रथमान्तम् अस्ति, गच्छामि इति उत्तम पुरुष एकवचनम् अस्ति इति पदज्ञानं भवेत्। तदनन्तरं पदार्थज्ञानं भवेत्। तदनन्तरं वाक्यार्थस्य ज्ञानं भवति। तर्हि वाक्यार्थ ज्ञानाय
पदज्ञानम पुनः पदार्थ ज्ञानम कारणम अस्ति। सभी में ही है। मान लीजिए जैसे आप बंगला में कोई शब्द बोल दीजिए, हमको उसका अर्थ पता नहीं है, तो हमको नहीं पता चलेगा वाक्य का अर्थ। अंग्रेजी कोई बोल रहा है, आपको अंग्रेजी का पद का अर्थ ज्ञान नहीं, तो आपको कुछ पता नहीं चलेगा। तो ये अनुभव से क्या सिद्ध होता है? अर्थ, जो वाक्य का अर्थ जानने के लिए पद का ज्ञान होना और पदार्थ का ज्ञान होना कारण है। इसलिए शब्दबोध प्रक्रिया में पदज्ञानम तो करणम द्वारम तत्र पदार्थ थी। पदज्ञान करण है और पदार्थ ज्ञान कारण है। पदज्ञानम करणम अस्ति, पदार्थ ज्ञानम कारणम अस्ति। पदज्ञानम करणम अस्ति, पदार्थ ज्ञानम कारणम अस्ति। ठीक है। तर्हि अस्मिन् वाक्ये चत्वारि पदानि सन्ति। अन्त्यम, हल, इत, स्यात्। ठीक है। अधुना मनसि एवं चिन्तयन्तु, यथा भवान् अदेङ्गुणा एवं चिन्तयतु। अदेङ्गुणा इति सूत्रमस्ति, गुणसंज्ञा भवति आ ए ओ। किन्तु भवान् अदेङ्गुणः इति सूत्रं न पठितवान्। आद्गुणः इति सूत्रं पठति चेत् आद्गुणः इति सूत्रस्य अर्थः ज्ञातुं शक्यते वा? गुणः भवति, गुणः कः इति न ज्ञायते। अतः आद्गुणः इति सूत्रं पठनीयम् अस्ति चेत् आदौ अदेङ्गुणः इति सूत्रं पठनीयम्। वृद्धिरेचि इति सूत्रं पठति चेत् आदौ वृद्धिरादैच् इति सूत्रं पठनीयम्। वृद्धिरादैच् इति सूत्रं वृद्धि शब्दस्य अर्थं प्रतिपादयति, तदनन्तरं वृद्धिरेचि इति सूत्रस्य अर्थः ज्ञातुं शक्यते। हल, ये जो पद है, ये केवल पाणिनीय व्याकरण में ही आया है और तो कहीं नहीं आया। यदि भवान इंटरनेट मध्ये संस्कृत टू इंग्लिश डिक्शनरी सर्च करोति चेत् तत्र हल पदस्य अर्थः ज्ञातुं न शक्यते। रामः इत्यस्य कः अर्थः इति तत्र दत्तमस्ति। स्यात् इत्यस्य अर्थः ज्ञात, अन्त्यम् इत्यस्य कः अर्थः इत्यपि तेन ज्ञातुं शक्यते, किन्तु हल इत्यस्य कः अर्थः इति तेन ज्ञातुं न शक्यते। तो हल, इसका अर्थ तो हमको नहीं पता है। अभी आप लोगों को व्याकरण पहले से पढ़ ली, इसलिए आपको हल का अर्थ पता है कि हल का मतलब हा या वाह, लेकिन ऐसा सोच लीजिए कि नहीं पढ़ा है, तब हल पदस्य कः अर्थः इति कश्चित् पृच्छति चेत् वक्तुं शक्यते। नाम तदा तेन अस्य अर्थः ज्ञातुं न शक्यते। हल पदस्य यदि अर्थः न ज्ञायते चेत् हलन्त्यम् इति सूत्रस्य अर्थः ज्ञातुं न शक्यते। कारणं
पदार्थ ज्ञानम बिना वाक्यस्य अर्थः ज्ञातुम न शक्यते। पदार्थ ज्ञानम प्रति वाक्यार्थ ज्ञानम प्रति पदार्थ ज्ञानम कारणम अस्ति। तस्मात् हल इति पदस्य अर्थः न ज्ञायते। तस्मात् हलन्त्यम् इति सूत्रस्यापि अर्थः ज्ञातुं न शक्यते। अतः आदौ अस्माभिः तत् सूत्रं पठनीयं येन हल पदस्य अर्थः प्रतिपाद्यते। आदौ अस्माभिः किं कर्तव्यं? हल पदस्य अर्थः कः इति ज्ञानं कर्तव्यं। यदा हल पदस्य अर्थः ज्ञानं भविष्यति तदा हलन्त्यम् इति सूत्रस्य अर्थः ज्ञातुं शक्यते। अतः आदौ हलन्त्यम् इति सूत्रस्य अध्ययनात् पूर्वं तत्सूत्रं पठनीयं येन हल पदस्य अर्थः प्रतिपाद्यते। यथा गुणपदस्य अर्थ प्रतिपादनाय भगवता पाणिनिना सूत्रं कृतम् अदेङ्गुणः, वृद्धिपदस्य प्रतिपादनाय सूत्रं कृतं वृद्धिरादैच, तथैव हलपदस्य अर्थ प्रतिपादनाय अपि सूत्रं कृतम् अस्ति। सूत्रमस्ति आदिरन्तेन सहेता। आदिरन्तेन सहेता। अतः हलन्त्यम् इति सूत्रात् पूर्वम् आदिरन्तेन सहेता इति सूत्रम् अस्माभिः पठनीयम्। तदनन्तरमेव हलन्त्यम् इति सूत्रं पठितुं शक्यते। आदिरन्त्येन सहेता। अस्मिन् सूत्रे आदिः इति प्रथमान्तं पदम्, अन्तेन इति तृतीयान्तं पदम्, सः इति अव्ययपदम्, इता इति तृतीयान्तं पदम्। चत्वारि पदानि सन्ति। एवं च चतुर्णां पदानां सम्मेलनेन वाक्यं भवति अन्तेन इता सह आदिः। मध्यगानाम् इत्यस्य आक्षेपः क्रियते। मध्यगानां गानां संज्ञा भवति, संज्ञा स्यात्। अन्तेन इता सह आदिः मध्यगानां संज्ञा स्यात् इति अस्य सूत्रस्य वाक्यं भवति। ठीक है। अधुना एकः प्रश्नः अस्ति। गाम आनय इति कश्चित् वदति चेत् अस्य अर्थः ज्ञायते न वा? गाम आनय मतलब गाय को, बंगला में गोरु, गोरु को लाओ। अधुना अरुणाम गाम आनय अस्य कः अर्थः? हाँ। अरुण मतलब रक्तवर्ण विशिष्ट। एताम गाम आनय, आविष्कार है? एताम नहीं होगा, ऐसा एतम एते, एताम भी होगा लेकिन वहां एताम वाला नहीं है, उसको छोड़ के बता।
एनीम गामान है, अभी चलो छोड़ दो, एनीम गामान है। एनीम गाम आनय। एनीम नहीं, मृग नहीं भाई, गाम बोल रहे हैं, एनीम गाम आना है। एक आप लोगों ने पढ़ा हो स्त्री प्रत्यय में एक सूत्र है, वरुणात अनुदात्तात तोपधात तो न। एनी का मतलब है श्वेता, श्वेताम गाम आने, ठीक है। एनी एता, रोहिणी रोहिता, लोहिनी लोहिता, ठीक है। तो गाम का अर्थ पता है, उसका विशेषण जो एनी है उसका अर्थ पता नहीं है, तो वाक्य का अर्थ पता नहीं चले। अधुना अंत्यः कः भवति इति अस्माभिः ज्ञायते, न ज्ञायते चेत कोशेन ज्ञातुम शक्यते। शब्द कोश में अंत शब्द का अर्थ मिल जाएगा। आदि कः अस्ति इति कोशेन ज्ञातुम शक्यते, किंतु इता इत इति पदस्य अर्थः तो व्याकरणेन एव ज्ञायते। पुनः इत पदस्य अर्थः हलन्त्यम् इति सूत्रेण प्रतिपाद्यते। अतः अन्त्यः कः भवति इति वक्तुं शक्यते, किन्तु अन्त्यः इत कः अस्ति इति ज्ञातुं न शक्यते। गाय को जानता है, लेकिन एनी गाह, एनी गौः, एनी या गौः ताम आनय। अधुना एनी गौः का तो अन्त्यः कः अस्ति इति ज्ञायते, अन्त्यः इत कः अस्ति इति ज्ञानं न संभवति यावत् इत कः अस्ति इति ज्ञानं नास्ति। तर्हि आदौ इत इत्यस्य कः अर्थः इति अस्माभिः विचारः कर्तव्यः। तो इत पदस्य अर्थः हलन्त्यम् इति सूत्रेण ज्ञायते। अतः आदिरन्तेन सहेता इति सूत्रात् पूर्वं हलन्त्यम् इति सूत्रं पठनीयं, तदा आदिरन्तेन सहेता इति सूत्रस्य अर्थः ज्ञातुं शक्यते। किंतु हलन्त्यम् इति सूत्रस्य अध्ययनम् आदिरन्तेन इति सूत्रात् पूर्वं न संभवति। तत्र हल् इति पदस्य अर्थः न ज्ञायते। हल् इति पदस्य अर्थः आदिरन्तेन सहेता इति सूत्रेण प्रतिपाद्यते। इत इति पदस्य अर्थः हलन्त्यम् इति सूत्रेण प्रतिपाद्यते। तस्मात् हलन्त्यम् इति सूत्रस्य अर्थज्ञानं विना आदिरन्तेन सहेता इति सूत्रस्य अर्थः ज्ञातुं न शक्यते। आदिरन्तेन सहेता इति सूत्रस्य अर्थज्ञानं विना हलन्त्यम् इति सूत्रस्य अर्थः ज्ञातुं न शक्यते। परिपूरकम् अस्ति। जब एक एक का परिपूरक होगा तो प्रायः वहां पर कुछ भी नहीं होता है। वो किसी किसी जैसे वो हो रहा है, मान लो साक्षात्कार हो रहा है, 3 परीक्षक है, एक दस्तखत नहीं कर रहा है कि नहीं हम दस्तखत नहीं करेंगे, तो वो साक्षात्कार नहीं, कैंसिल होना पड़ेगा। तीनों की सम्मति उसमें देनी होगी। तीनों यदि किसी कैंडिडेट का चयन किए, 2 दस्तखत करे, तीसरा करे नहीं, इसके नाम पर हम दस्तखत नहीं करें, तो वो चयन नहीं होगा। तो सापेक्षता की जब स्थिति होती है तो वो कार्य हो नहीं होने की संभावना ज्यादा है। कोई कोई जो गोपनीय जगह होती वहाँ 2 लोगों के पास चाबी होती, जब दोनों लोग खोलते हैं तब वो खुलता है। जैसे बैंक में लॉकर है तो एक माने 2 लोग, आपके पास भी चाबी होगी, उसके पास, दोनों जब खोलेंगे तब खुलेगा। आप भी जाके केवल नहीं खोल सकते, वो भी नहीं खोल सकते। तो एक दूसरे के अधीन। तो इसको अन्योन्याश्रय बोलते हैं शास्त्र की भाषा में। जो पराधीनता है, एक दूसरे के प्रति जो अधीनता है, तो उसको अन्योन्याश्रय दोष बोलते हैं। अन्योन्याश्रय।
अन्योन्याश्रय। ठीक है? हाँ नहीं ठीक है, इसके बाद से लेते आइएगा। तो अन्योन्याश्रय दोषः यदि भवति चेत तत्र कार्यम दुष्करम अस्ति, न भवति। और यदि हलंत्यम और आदिरंत्यन सहिता ये सूत्रों को नहीं समझ पाए तो फिर किसी सूत्र को नहीं समझ सकते, क्योंकि प्रत्याहार सबसे पहली प्रक्रिया है। उन तो व्याकरण का अर्थ पता चलने वाला आगे नहीं। तस्मात् अन्योन्याश्रय दोषः यदा भवति तदा तस्य परिहारः आवश्यकः अस्ति। जैसे 3 स्थितियों में अन्योन्याश्रय दोष होता है: उत्पत्ति, स्थिति और ज्ञान। उत्पत्तौ स्थितौ ज्ञाने च अन्योन्याश्रय दोषः भवति। उत्पत्तौ स्थितौ ज्ञाने च। जैसे देखिए, सिंह और वन, अरण्य। अभी तो मान लीजिए फॉरेस्ट डिपार्टमेंट है ये सब, किंतु तथापि तथा रक्षा नास्ति बनाना। यस्मिन् वने सिंहः वसति तस्मिन् सिंहाधिक्यं वा अस्ति चेत् तत्र जनाः न प्रविशन्ति, तत्रत्य वृक्षाणां कर्तनं न कुर्वन्ति। अतः सिंहाधीना अस्ति वनस्य स्थिति। पुनः वनमेव न स्यात् तर्हि सिंहस्य स्थितिः न संभवति। तस्मात् सिंहस्य स्थितिः वनाधीना अस्ति, वनस्य स्थितिः सिंहाधीना अस्ति। परस्पराश्रयत्वम् अस्ति। तो स्थिति, सिंहस्य स्थिति वनाधीना, वनस्य स्थिति सिंहाधीना। स्थितौ अन्योन्याश्रय दोषः अस्ति। किंतु स्थितौ यः अन्योन्याश्रय दोषः भवति तस्य राजाज्ञया परिहारः संभवति। ठीक है, किसी वन में सिंह नहीं है, लेकिन सरकार ने नियम बना दिया कि यहाँ से आप पत्ता भी नहीं ले सकते। पत्ता लेंगे तो आपको जेल में डाल दिया जाएगा, तो लोग नहीं काटे। सुरक्षा बिठा दिए। तो राजाज्ञया स्थितौ यः अन्योन्याश्रय दोषः भवति तस्य परिहारः संभवति। आजकल सिंह भी वन में नहीं है, शहर में है, पिंजरा में बंद है कि नहीं? चिड़ियाघर में वो अथवा पिंजरे में बैठा हुआ है, तो वन के बिना भी है। तो राजाज्ञया, अन्यथा जनाः हननं करिष्यन्ति। तो स्थितौ यः अन्योन्याश्रय दोषः भवति तस्य परिहारः राजाज्ञया संभवति। उत्पत्तौ, ये लोग बोलते पहले वृक्ष था कि बीज था, पहले बीज हुआ कि वृक्ष हुआ। बीज के बिना वृक्ष संभव नहीं है, वृक्ष के बिना बीज संभव नहीं। तो सबसे पहले क्या आया? ये उत्पत्ति में अन्योन्याश्रय दोष है। तो ऐसे अन्योन्याश्रय, उत्पत्ति वाला जो अन्योन्याश्रय दोष है उसका अनादित्वात् समाधान करना चाहिए। अनादि है, एक चीज को भी मान लो, चाहे एक बीज को अनादि मान लो, चाहे एक वृक्ष को अनादि। वृक्ष ही पहले था ऐसा नहीं कह सकते, अथवा बीज ही पहले था ऐसा नहीं कह सकते। तस्मात् उत्पत्तौ यः अन्योन्याश्रय दोषः अस्ति तस्य अनादित्वात् समाधानं कर्तव्यम्। राजाज्ञया परिहारः कर्तव्यः।
उत्पत्तौ यः अन्योन्याश्रयः तस्य अनादित्वात् समाधानं कर्तव्यम्। एकस्य कस्यचित् अनादित्वं स्वीकर्तव्यम्। अधुना ज्ञाने अत्र द्वयोः सूत्रयोः अर्थज्ञाने अन्योन्याश्रय दोषः अस्ति। हलन्त्यम् इति सूत्रस्य अर्थज्ञानम् आदिरन्तेन इति सूत्रस्य अर्थज्ञानं विना न संभवति। आदिरन्तेन सहिता इति सूत्रस्य अर्थज्ञानं हलन्त्यम् इति सूत्रस्य अर्थज्ञानं विना न संभवति। तस्मात् अत्र ज्ञाने अन्योन्याश्रय दोषः अस्ति। ज्ञाने अन्योन्याश्रय दोषः कथं परिहरणीयः इति समस्या आगच्छति। अतः ज्ञाने यः अन्योन्याश्रय दोषः भवति तस्य परिहाराय भिन्न भिन्नोपायाः सन्ति, नाना उपायाः सन्ति, कश्चित् एकः उपायः नास्ति। अतः अनयोः सूत्रयोः यः अन्योन्याश्रय दोषः समागतः तस्य परिहाराय भट्टोजी दीक्षितेन एकः उपायः कृतः। हलन्त्यम् इति सूत्रं पाणिनीय व्याकरणे एकमेव अस्ति, किन्तु सूत्रद्वयं कृतं। हलन्त्यम् इति सूत्रस्य आवृत्तिः कृता। हलन्त्यम् हलन्त्यम् इति सूत्रद्वयं कृतं। किं कृतं? सूत्रद्वयं कृतम्। हलन्त्यम हलन्त्यम, ठीक है। अधुना इदं हलन्त्यम सूत्रं भट्टोजी दीक्षितस्य अस्ति, इदं च पाणिनेः अस्ति। अधुना अस्मिन् सूत्रे कति पदानि? तो हलन्त्यम इत्यस्मिन् सूत्रे एकमेव पदम् अस्ति, हलन्त्यम इति प्रथमान्तं पदम्। हलन्त्यम इति प्रथमान्तं पदम्। हाँ, भट्टोजी दीक्षितस्य यद् हलन्त्यम तत्र एकमेव पदम् अस्ति, हलन्त्यम इति प्रथमान्तं पदम्। इदं च समस्तं पदम् अस्ति। कीदृशं पदम् अस्ति? पुनः अत्र षष्ठी तत्पुरुषः अस्ति, हलः अन्त्यम्। कः समासः अस्ति? हलः अन्त्यम् इति यस्य अर्थः। हलः अन्त्यम् इति हलन्त्यम्। अत्रापि इत् पदस्य अनुवृत्तिः क्रियते। अभी समस्या इस सूत्र में भी तो हल पद है, लेकिन इस सूत्र में जो हल पद है उस हल से हमको 14वां सूत्र लेना है। हल कपय ससर हल, वो सूत्र तो हमको पता चल चुका है कि नहीं चल चुका है? तस्मात् हल इति सूत्रस्य ज्ञानाय तु कस्यापि आवश्यकता नास्ति। हल इति सूत्रं तु अस्माभिः पठितम् अस्ति। हलन्त्यम् इति सूत्रात् पूर्वमेव हल इति सूत्रं पठितम् अस्ति। पुनः हल इति सूत्रस्य अध्ययने अन्यस्य कस्यापि सूत्रस्य आवश्यकता नास्ति। अतः आदौ अस्माभिः हल इति सूत्रं पठितम् अस्ति, तदेव हल इति पदेन ग्राह्यम् अस्ति। तस्मात् हलः इत्यस्य अर्थः अस्ति हल इति सूत्रस्य, हल इति सूत्रस्य। एवं च अस्य अर्थः भवति हल इति सूत्रस्य अन्त्यम् इत्संज्ञं भवति। हल इति सूत्रस्य अन्त्यम् इत्संज्ञं भवति। तो हल इति सूत्रस्य अन्त्यं किम् अस्ति? ला, तस्य इत्संज्ञा भवति।
चतुर्दशसूत्रमस्ति। भट्टोजी दीक्षितस्य यद् हलन्त्यम् इति सूत्रमस्ति तत्र हल्पदेन चतुर्दशसूत्रस्य ग्रहणं कर्तव्यमस्ति। पाणिनीयसूत्रे यद् हल्पदमस्ति तेन हल् प्रत्याहारस्य ग्रहणं कर्तव्यमस्ति। तथा अतः भट्टोजी दीक्षितस्य सूत्रस्य अर्थज्ञानाय अन्यस्य सूत्रस्य आवश्यकता नास्त्येव। हल् इति पदस्य आदौ एव ज्ञानम् अस्माकं जातमस्ति। तस्मात् इत् पद इत् हल् इति सूत्रे अन्त्यः अस्ति लकारः, तस्य नाम अस्ति इत्। तस्मात् अधुना इत् कः अस्ति इति ज्ञातं न वा? हल् सूत्रस्य लकारः अस्ति इत्। आदिरन्तेन सहिता इति सूत्रज्ञाने का समस्या आसीत्? इत् कः अस्ति इति ज्ञानं नैव आसीत्। अधुना ज्ञानं जातं न वा? यत् ला अस्ति इत्। तस्मात् अधुना आदिरन्तेन सहिता इति सूत्रस्य अर्थः ज्ञातुं शक्यते। तस्य यदा अर्थज्ञानं भविष्यति चेत् हल् प्रत्याहारस्य सिद्धिः भविष्यति। हल् प्रत्याहारस्य सिद्धिः भविष्यति चेत् हलन्त्यम् इति सूत्रस्य अर्थः ज्ञातुं शक्यते। तस्मात् अन्योन्याश्रयस्य परिहारः भवति। ठीक है, तर्हि अद्य एतावदेव भवति। एतावत्पर्यन्तं चिन्तनं विधाय पुनः आगच्छन्तु। यः उच्चारणं कर्तुम् इच्छति अद्य सा पारायणं कारयिष्यति। अतः संज्ञाप्रकरणस्य पारायणं कुर्वन्तु। येषां याने क्लेशः अस्ति, शीघ्रं यानमस्ति, ते गन्तुं शक्नुवन्ति। किन्तु ये शुद्धं पारायणं ज्ञातुम् इच्छन्ति तर्हि सः 15 क्षणं यावत् 20 क्षणं यावत् पारायणं कारयिष्यति। ठीक है, अतः ते तिष्ठन्तु। आप जा सकते हैं स्वामी जी। ये थोड़ा उच्चारण करवाएगा वो। आप पारायण करना चाहें तो रख सकते हैं। हाँ ठीक है, तो रहिए। ध्यानं कुर्मः। ठीक है, जिनको जाना है, कोई यान की समस्या हो वो जा सकते हैं, अन्यथा वो मूल का उच्चारण करवाएगा, संज्ञा प्रकरण का। वो लोग रहिए 20 मिनट बाद। श्री गुरुभ्यो नमः। हरिः ओम। पुनः श्री गुरुभ्यो नमः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम। আমি একবার বলবো, আপনারা দুবার করে বলবেন। स्थापकाय च धर्मस्य
सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्ताम् शारदां प्रणमाम्यहम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्ताम् शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे ॐ
नमः पाणिनि कात्यायन ॐ नमः पाणिनि कात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय कर्तृभ्यः ऋषिभ्यः नमो महद्भ्यः गुरुभ्यः ॐ नमः पाणिनि कात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय कर्तृभ्यः ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तम् तस्मै पाणिनये नमः येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तम् तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् प्रणतोऽस्मि मुनित्रयम् वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं
पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। প্রথম থেকে আরেকবার ছাপো গাইস। এখানে যেখানে যুক্তাক্ষরগুলো আছে ধর্মস্য, ওই রেফ আর মকার, ওখানে যুক্তাক্ষরের আগে একটু সময় দিতে হয়, পরে সংযোগ থাকলে তার আগে গুরু সংজ্ঞা হয়, সেজন্য ধর্মস্য এটা প্রথমে রেফটা উচ্চারণ করে দেওয়ার মানে ধর্মস্য এরকম, ধর্মস্য সব জায়গাতে ওরকম চলবে। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे सर्वधर्मस् स्वटा संयुक्त আছে যেন ধর্মস্বরূপিণে, সর্বধর্মস্বরূপিণে, সর্বধর্মস্বরূপিণে, अवतार वरिष्ठाय रामकृष्णाय ते नमः। রামকৃষ্ণ কৃষ্ণ, যেখানে দুটো বর্ণ আছে, একটা বর্ণ উচ্চারণ করার পর একটু থেমে সেকেন্ডটা উচ্চারণ করতে হবে। রামকৃষ্ণ, রামকৃষ্ণায় তে নমঃ। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या, सर्वविद्यास्वरूपान्ताम् शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः येनाक्षरसमाम्नायम्
येनाक्षर क्षरकश येनाक्षर समाम्नायम् येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तम् तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। शांति। ओम शांति शांति शांति। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु।